स्तोष्ये भक्त्या विष्णुमनादिं जगदादिं यस्मिन्नेतत् संसृतिचक्रं भ्रमतीर्थं यस्मिन् दृष्टे नश्यति तत् संसृतिचक्रं तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे यस्यैकांशादित्थमशेषं जगदेतत् प्रादुर्भूतं येन पिनद्धं पुनरित्थं येन व्याप्तं येन विबुद्धं सुखदुःखैः तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे सर्वज्ञो यो यश्च हि सर्वः सकलो यो यश्चानन्दोऽनन्तगुणो यो गुणधामा यश्चाव्यक्तो व्यस्तसमस्तः सदसद्यः तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे यस्मादन्यन्नास्त्यपि नैवं परमार्थं दृश्यादन्यो निर्विषयज्ञानमयत्वात् ज्ञातृज्ञानज्ञेयविहीनोऽपि सदाज्ञः तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे आचार्येभ्यो लब्धसुसूक्ष्माच्युततत्त्वाः वैराग्येणाभ्यासबलाच्चैव दृढिन्ना भक्त्यैकाग्र्यध्यानपरायं विदुरीशं तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे प्राणानायं व्योमिति चित्तं हृदि रुद्ध्वा नान्यत् स्मृत्वा तत्पुनरत्रैव विलाप्य क्षीणे चित्ते भाद्रशिरस्मीति विदुर्यम् तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे यं ब्रह्माख्यं देवमनन्यं परिपूर्णं हृत्स्थं भक्तैर्लभ्यमजं सूक्ष्ममतर्क्यम् ध्यात्वात्मस्थं ब्रह्मविदोऽयं विदुरीशं तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे मात्रातीतं स्वात्मविकासात्मविबोधम् ज्ञेयातीतं ज्ञानमयं हृद्युपलभ्य भावग्राह्यानन्दमनन्यं च विदुर्यं तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे यद्यद्वेद्यं वस्तु सतत्त्वं विषयाख्यं तत्तद्ब्रह्मैवेति विदित्वा तदहं च ध्यायन्त्येवं
सनकाद्यामुनयोजम् तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे यद्यद्वेद्यं तत्तदहं नेति विहाय स्वात्मज्योतिर्ज्ञानमयानन्दमवाप्य तस्मिन्नस्मीत्यात्मविदोऽयं विदुरीशम् तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे हित्वा दृश्यमशेषं सविकल्पं मत्वाशिष्टं भादृशिमात्रं गगनाभं त्यक्त्वा देहं यं प्रविशन्त्यच्युतभक्ताः तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे सर्वत्रास्ते सर्वशरीरी न च सर्वः सर्वं वेत्त्येवेहनयं वेत्ति च सर्वः सर्वत्रान्तर्यामि तयेत्थं यमयन्यः तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे सर्वं दृष्ट्वा स्वात्मनि युक्त्या जगदेतत् दृष्ट्वात्मानं चैवमजं सर्वजनेषु सर्वात्मैकोऽस्मीति विदुर्यं जनहृत्स्थं तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे सर्वत्रैकः पश्यति जिघ्रत्यथ भुङ्क्ते स्प्रष्टा श्रोता बुध्यति चेत्याहुरिमं यम् साक्षी चास्ते कर्तृषु पश्यन्निति चान्ये तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे पश्यन् शृण्वन्नत्र विजानन् रसयन् जिघ्रद्बिभ्रद्देहमिमं जीवतयेत्थम् इत्यात्मानं यं विदुरीशं विषयज्ञम् तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे जाग्रद्दृष्ट्वा स्थूलपदार्थानथ मायां दृष्ट्वा स्वप्नेथापि सुषुप्तौ सुखनिद्राम् इत्यात्मानं वीक्ष्य मुदास्ते चतुरीये तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे पश्यन् शुद्धोऽप्यक्षर एको गुणभेदात् नानाकारान् स्फाटिकवद्भाति विचित्रः भिन्नश्चिन्नश्चायमजः कर्मफलैर्यः तं संसारध्वान्तविनाशं हरिमीडे
तं संसारध्वान्तविनाशं हरिमीडे ब्रह्मा विष्णु रुद्रहुताशौ रविचन्द्रौ इन्द्रो वायुर्यज्ञ इतीत्थं परिकल्प्य एकं सन्तं यं बहुधाहुर्मतिभेदात् तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे सत्यं ज्ञानं शुद्धमनन्तं व्यतिरिक्तं शान्तं गूढं निष्कलमानन्दमनन्यम् इत्याहादौ यं वरुणोऽसौ भृगवेजम् तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे कोशानेतान् पञ्चरसादीनतिहाय ब्रह्मास्मीति स्वात्मनि निश्चित्य दृशिस्थम् पित्राशिष्टो वेद भृगुर्यं यजुरन्ते तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे येनाविष्टो यस्य च शक्त्या यदधीनः क्षेत्रज्ञोऽयं कारयिता जन्तुषु कर्तुः कर्ता भोक्तात्मात्र हि यच्छत्यधिरूढः तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे।